हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलम पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं समृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एकेचो वयदत गावो हि जज्ञिरे तस्मात् जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षुः सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलम पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं समृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एकेचो वयदत गावो हि जज्ञिरे तस्मात् जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षुः सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलम पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं समृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एकेचो वयदत गावो हि जज्ञिरे तस्मात् जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षुः सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलम पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं समृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात्
द्युस्तस्मात् जायत तस्मादश्वा अजयन्ते वेदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुकाउरु पादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतीक्ष्णोद्यो समवर्तत तदभ्यां भूमिर्दिश श्रोतात तथा लोका कल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमेजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति दैवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा दैवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्च तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्च तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्ते वेदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुकाउरु पादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतीक्ष्णोद्यो समवर्तत तदभ्यां भूमिर्दिश श्रोतात तथा लोका कल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमेजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति दैवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा दैवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्च तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्च तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्ते वेदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुकाउरु पादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतीक्ष्णोद्यो समवर्तत तदभ्यां भूमिर्दिश श्रोतात तथा लोका कल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमेजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति दैवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपाद उदयित पुरुषपादस्य भवत पुनः ततो विश्वव्यक्रम शासनानस्ने अभि तस्माद् विराळ जायते विराजोधि पुरुष स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा दैवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्च तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्च तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्ते वेदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुकाउरु पादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वायुरजायत नाभ्या आसीदन्तरिक्षतीक्ष्णोद्यो समवर्तत तदभ्यां भूमिर्दिश श्रोतात तथा लोका कल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमेजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति दैवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं
पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयितपुरुषपादस्य भवत पुनः ततो विश्वव्याक्रमशासनानस्ने अभि तस्माद् विराळ जायते विराजोऽधि पुरुषः स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एके च वयदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान् दृश्चाग्नि च प्राणद्वायुर्जायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां देवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयितपुरुषपादस्य भवत पुनः ततो विश्वव्याक्रमशासनानस्ने अभि तस्माद् विराळ जायते विराजोऽधि पुरुषः स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एके च वयदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान् दृश्चाग्नि च प्राणद्वायुर्जायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां देवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयितपुरुषपादस्य भवत पुनः ततो विश्वव्याक्रमशासनानस्ने अभि तस्माद् विराळ जायते विराजोऽधि पुरुषः स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् द्युस्तस्मात् जायत तस्मादश्वा अजयन्त एके च वयदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान् दृश्चाग्नि च प्राणद्वायुर्जायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां देवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः। हरि ओम सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमि विश्वतो वृत्ताष्टंगुलं पुरुषम एवेदं सर्वयत भूतं यच्च भव्यमुतामृतो तस्य शाणो यदिन्ने नातिरोहति एतावानस्य महिमातो जायश्च पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं देवी त्रिपाद उदयितपुरुषपादस्य भवत पुनः ततो विश्वव्याक्रमशासनानस्ने अभि तस्माद् विराळ जायते विराजोऽधि पुरुषः स जातो अत्यरिष्यत् पश्चात् भूमिमथो पुर यत पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि दाज्य ग्रीष्म इंद शरदवि तं यज्ञं बहर्षि प्रोक्षणं पुरुषं जातमग्रतं तेन देवा अजयन्त साध्या ऋषयश्चे तस्माद् ज्ञात सर्वभूतं संवृतं पशुदाज्यं पशुन्दाश्चक्रे वायव्येण नारायण ग्रामश्चे तस्माद् ज्ञात बृहतरुच सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात्
द्युस्तस्मात् जायत तस्मादश्वा जयन्ते केचो वैदत गावहि जज्ञिरे तस्मा जाता अजावय यत पुरुषो वेदुदो कदिदा विकल्पयन् मुखं किमस्य किउ बाहुका उरुपादोच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत उरुतदस्येदवश्यं पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्षो सूर्य अजायत मुखान् दृश्चाग्नि च प्राणद्वायुर्जायत नाभ्या आसीदन्तरिक्षतिष्णोद्यो समवर्तत पदभ्यां भूमिर्दिश श्रोतात तथा लोका अकल्पयन् सप्तस्यान् परिदय स्त्री सप्तं समिदं कृत्वां दैवायनं तन्मानाम् अबन्धं पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हणाकं महिमानं सचन्तेऽत्र पूर्वसाध्या सन्ति देवाः ओम अतो दैवा अवन्तुनो यतो विष्णुर्विच्चक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विच्चक्रमे त्रेधानि ददे पदं समुद्रमस्य पांसुरे त्रीणि पदा विच्चक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णुकर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युजसकाः तद्विष्णुं परमं पदं सदा पश्यन्ति सूरय दिव्यो चक्षुराततं तद्विप्रो विपण्यो जागृवासं समिन्दते विष्णुर्यत्परमं पदम् ॐ देवस्य वा सवितु प्रसवे चिर्णु बाहुभ्यां पुष्णो हस्ताभ्याम् अग्नस्तेजसा सूर्यस्य वर्चसेनामि बलाय श्रीयशण्यनाद्याय ॐ भूर्भुवस्वः अमृत अभिषेकस्तु शान्ति पुष्टिस्तुष्टिश्चास्तु ॐ शान्ति शान्ति शान्तिः।